अथ सप्तमोऽध्यायः श्री सद्गुरुर्वाच एवं संकीर्तयन् कृष्णं प्रेम भक्तिं विवर्धयन् जगाम उपरतिं लोके नितरां सदृढव्रतः अचिरेणैव कालेन नवयौवन विग्रहः त्यक्त्वा स्वमातरं वृद्धां साध्वीं विष्णुप्रियां तथा स्वगृहान् निर्गतो रात्रौ वञ्चयित्वा च वैष्णवान् गङ्गातटस्थितं लब्ध्वा यतिं केशवभारतीं चतुर्थमाश्रमं व्यजे दृढवैराग्यसंयुतः सर्वत्यागं विना लोके कलिकल्मषदूषिते नामकीर्तनमाहात्म्ये प्रचारः खलु दुष्करः एवं संकल्प्य भगवान् स्वच्छन्दगदिरीश्वरः परिव्राजकरूपेण प्रददौ अभयं प्रभुः नाम्ना श्रीकृष्णचैतन्यः काशाय परिवेष्टितः प्रतस्थे श्रीवनायैव कृष्णभक्तिरसुमदः इतस्ततो विचण्वन्तो वैष्णवा गौरकेशवं यतिवेषधरं दृष्ट्वा रुरुदुः दुःखिताभृशम् अनालोक्य च तान् भक्तान् आत्मानं नेतुमागतान् महात्मा कृष्णचैतन्यः शुक्रोशप्रेमपूर्वकम् श्रीकृष्णचैतन्य उवाच हा कृष्ण करुणा सिन्धो क्वासि क्वासि महाभुजा प्राणवल्लभ गोविन्दा हा हा राधा मनोहरा आगच्छ शीघ्रं गोपाला विरहेण दुनुम्यहं भक्तवत्सला गोविन्दा दीनं मां किमुपेक्षसे व्यर्थमेव गतं कृष्ण जीवितं मम माधव दर्शनं तव सम्प्राप्य सफलं भवतु प्रभो कदा वीक्षे तव मुखम् आनन्दरससुन्दरं कदा द्रक्ष्यामि गोविन्द तव लीलावनं महत् न कामये धनं दारान् कवितां कीर्तिमेव च प्रार्थये त्वयि गोविन्द भक्तिं मे ये जन्म जन्मनि संसार सिन्धौ पतितं मोहग्रस्तं इमं जनं भावये प्राणकान्ता त्वत्पादपद्मपरागवत् पाहि मां कृष्ण भक्तवत्सला माधव त्वां विना मे गतिर्नास्ति शरणं भव केशव श्री सद्गुरुर्वाच इति संकीर्तनं कुर्वन् प्ररुदं श पुनः पुनः गन्तुं वृन्दावनं मार्गे दधावे प्रेममोहितः वैष्णव सान्त्वयामासुः प्रेमपूर्वं मुहुर्मुहुः किन्तु प्रेमभराक्रान्तो न सस्मार गृहं प्रभुः भक्ते कथञ्चिदानीतो गौराङ्गो मातुरग्रतः प्रेमभक्तिवशो भूत्वा रुरोद बहुधा तदा अथ मात्राभ्यनुज्ञातो जगन्नाथपुरीं गतः दारुरूपं परं ब्रह्म ददर्श यतिशेखरः तस्य दर्शनमात्रेण जगन्नाथस्य वै प्रभुः मूर्छितो न्यपतद्भूमौ बाष्परोमाञ्चभूषितः वासुदेवः सार्वभौमो भट्टाचार्यो यदृच्छया तत्रागतो महात्मानं ददर्श यति पुङ्गवम् तमानीय गृहं भक्त्या सान्त्वयामास पण्डितः मेने तमेव गौराङ्गम् अवतीर्णं गदाधरम् वेदान्तशास्त्रनिष्ठोऽपि सार्वभौमो महामनाः महाप्रभोः सङ्गमेन भक्तश्रेष्ठो भवत्सुधीः
नीलाचले जगन्नाथं नित्यं पश्यन् महाप्रभुः उवास तत्र भगवान् सार्वभौमादिसंयुतः तत्र संकीर्तयन् कृष्णं प्रेम भक्तिं प्रकाशयन् आनन्दं परमं लेभे रथयात्रा महोत्सवे अथ श्रीकृष्णचैतन्यः कुर्वं तीर्थाटनं प्रभुः लोके कलिं महाघोरं नाशयामास सत्वरं निवर्त्य वासुदेवादीन् स्वशिष्यान् प्रेमपूर्वकं नीलाचलात् प्रस्थितोऽयं श्रीविद्यानगरं ययुः पुण्ये गोदावरी तीरे रामानन्दमुपेत्य सः चक्रे प्रणयसल्लापं नानातत्त्वार्थसंयुतम् श्रीहरे नमः गोपिकाजीवनस्मरणं गोविन्दा गोविन्दा इति श्रीकृष्णप्रेमि महाप्रभु विरचितायां श्रीवैष्णवसंहितायां चतुर्थभागे महाप्रभुचरिते सप्तमोऽध्यायः।